ब्रह्मणां व्यापिवक्षब्रह्मणः सोमं प्रजापतिः ऋतेन सत्यमेन्द्रियाणि निपानकोशक्रमन्दहेन्द्रसेन्द्रियमिनवलो स्वाहा आमनावेदुता मासदप्रक्षिणापरन्दस्ते स्वाहा ब्रह्मज्ञानं प्रथमं पुरुषाभिषेमराजनुजवेनामादपुण्यामपमादय ततशु स्वाहा शिवनापृथिविनो भवानुकरणिमेचनिदच्छानामस्मः स्वाहा अघोरेभ्यो रघोरेभ्यो घोरमघोरेभ्यः सर्वेभ्यः सर्वेभ्यः नमः सर्वेभ्यः स्वाहा ओम घोरेभ्यो रघोरेभ्यो घोरमघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमः सर्वेभ्यः स्वाहा ओम घोरेभ्यो रघोरेभ्यो घोरमघोरेभ्यः सर्वेभ्यः सर्वेभ्यः नमः सर्वेभ्यः स्वाहा ओम घोरेभ्यो रघोरेभ्यो घोरमघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमः सर्वेभ्यः स्वाहा